श्रीगोपालसहस्रनाम स्तोत्रम्। ध्यानं कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली। गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दिवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्गमुदाकारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयलोत्पलार्चिततनुं गोगोपसङ्गावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषण भजे। स्तोत्रम्। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसु मत्स्यो भीमः कुहुर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरीप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दीप्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारीविनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्मसनातनः रेवतीरमणो रामश्चञ्चलचारुलोचन रामायणशरीरोऽयं रामी रामः श्रियपतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधाचित्तप्रमोदकः राधारतिसुखोपेतो राधामोहनतत्परः राधावशीकरो राधा हृदयाम्भोजषट्पदः राधालिङ्गनसम्मोहो राधानर्तनकौतुकः राधासञ्जातसम्प्रीति राधाकामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलीहाली हेली हलधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विधुः। विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधोमल नागो नवाम्भो विरुदो वीरहा वरदो बली गोपथो विजयी विद्वान् सिपिविष्टः सनातनः परशुरामवचोग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातकः द्वारकावासतत्त्वज्ञो हुताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबद्धाः वैषमी भक्तानुकारी भगवान् केशवोचलधारकः केशिहा मधुहा मोहि वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीलतः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्यादिकिञ्चितोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिवन्दनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशीकंसवधोमरः माधवो मधुहा माध्वी माध्वीको माधवो मधु मुञ्जाटवीगाहमानो धेनुकारिर्धरात्मज वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणार्वतकथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जनदेवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्देहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुहः कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नन्दीपवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मारुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुनावरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधोदामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवधकारकः। रुक्मिणी प्राणार्थाश्च सत्यभामा प्रियङ्करा। कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः। अङ्कुशो भूसुरो भामो भामको भ्रामको हरिः। सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः। प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः। महाधनो महावीरो वनमाला विभूषणः। तुलसीदामशोभाढ्यो जालन्धरविनाशनः। शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः। रविस्तमोहावह्निश्च वाडवो वडवानलः। दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः। गोपीनाथो महीनाथो वृन्दानाथो वरोधकः। प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः। गङ्गा च यमुनारूपो गोदावेत्रवती तथा। कावेरी नर्मदा तापी गण्डकी सरयूस्तथा। राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः। सुधामयो मृतमयो योगिनी वल्लभः शिवः। बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः। वंशी वंशधरो लोको विलोको मोहनाशनः। रवरावो रवो रावो बालो बालबलाहकः। शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः। पारदः पावनो हंसो हंसारूढो जगत्पतिः। मोहिनी मोहनो मायि महामायो महामखी। वृषो वृषाकपिः कालः कालीदमनकारकः। कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः। कोमलो वारुणो राजा जलजो जलधारकः। हारकः सर्वपापघ्नः परमेष्ठी पितामहः। खड्गधारी कृपाकारी राधारमणसुन्दरः। द्वादशारण्यसम्भोगी शेषनागफणालयः। कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः। हरिर्हरो नरो नारो नरोत्तमैषु प्रियः। गोपाली चित्तहर्ता च कर्ता संसारतारकः। आदिदेवो महादेवो गौरी गुरुरनाश्रयः। साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः। रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः। वनं वनीवनाध्यक्षो महावन्द्यो महामुनिः। स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः। गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः। वर्धन्यो वर्धनो वर्धि वार्धिन्यः सुमुखप्रियः। वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः। गोपालरमणी भर्ता साम्बकुष्ठविनाशनः। रुक्मिणीहरणः प्रेम प्रेमी चन्द्रावलीपतिः। श्रीकर्ता विश्वभर्ता च नरो नारायणो बलि। गणो गणपतिश्चैव दत्तात्रेयो महामुनि। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः। स्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभं। शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः। ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः। कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः। कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः। नन्दो नन्दी महानन्दी मादी मादनकः किली। मिली हिली गिली गोली गोलो गोलालयो गुली। गुग्गुली मारकी शाखी वटः पिप्पलकः कृति। मलेच्छः कालहर्ता च यशोदायश एव च। अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः। हंसो नारायणो लीलो नीलो भक्तिपरायणः। जानकीवल्लभो रामो विरामो विघ्ननाशनः। सहस्रांशुर्महाभानुर्वीरबाहुमहोदधिः। समुद्रोऽब्धिर्कूपारः पारावारः सरित्पतिः। गोकुलानन्दकारी च प्रतिज्ञापरिपालकः। सदा रामः कृपारामो महारामो धनुर्धरः। पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः। कम्बलाश्वतरो रामो रामायणप्रवर्तकः। द्योर्दिवो दिवसो दिव्यो भव्यो भावि भयापः। पार्वती भाग्यसहितो भ्राता लक्ष्मीविलासवान्। विलासी साहसी सर्वी गर्वी गर्वितलोचनः। मुरारीर्लोकधर्मज्ञो जीवनो जीवनान्तकः। यमो यमारिर्यमुनो यामी यामविधायकः। वंसुली पांसुली पांशुः पाण्डुरर्जुनवल्लभः। ललिता चन्द्रिका माली माली मालाम्बुजाशयः। अम्बुजाक्षो महायक्षो दक्षिश्चिन्तामणिः प्रभुः। मणिर्दिनमणिश्चैव केदारो बदराश्रयः। बदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः। अमरारिनिहन्ता च सुधा सिन्धुर्विधूदयः। चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः। श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः। श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः। वासुदेवो अप्रमेयात्मा केशवो गरुडध्वजः। नारायणः परं धाम देवदेवो महेश्वरः। चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः। भगवान् सर्वभूतेशो गोपालः सर्वपालकः। अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः। निराधारो निराकारो निराभासो निराश्रयः। पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः। क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः। विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः। देवकीगर्भसम्भूतो यशोदावत्सलो हरिः। शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः। अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः। निर्वाणनायको नित्यो नीलजीमूतसन्निभः। कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः। ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः। नन्दगोपकुमारार्यो नवनीताशनः प्रभुः। पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः। अनिरुद्धश्चक्रथः शारङ्पाणिश्चतुर्भुजः। गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः। वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः। तृणावर्तान्तको भीमो साहसो बहुविक्रमः। शकटासुरसंहारी बकासुरविनाशनः। धेनुकासुरसंघातः पूतनारिर्नृकेसरी। पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः। अप्रमेयः प्रभुः प्राज्ञो अप्रतर्क्यः स्वप्नवर्धनः। धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः। अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवतागुरुः। क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः। धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः। लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः। कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः। मन्दस्मिततमो गोपो गोपिकापरिवेष्टितः। फुल्लारविन्दनयनश्चाणुरान्ध्रनिषूदनः। इन्दीवरदलश्यामो बर्हिबर्हावतंसकः। मुरलीनिन्दाह्लादो दिव्यमाल्याम्बराश्रयः। सुकपोलयुगः सुभ्रूयुगलः सुललाटकः। कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् सुबलक्षणः। पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः। कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः। किरीटकुण्डलधरः कटकाङ्गदमण्डितः। मुद्रिकाभरणोपेतः कटिसूत्रविराजितः। मञ्जीररञ्जितपदः सर्वाभरणभूषितः। विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः। गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः। समस्तजगदानन्दः सुन्दरो लोकनन्दनः। यमुनातीरसञ्चारी राधामन्मथवैभवः। गोपनारीप्रियोदान्तो गोपीवस्त्रापहारकः। शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं। सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः। नरकासुरहारी च मुरारिर्वैरिमर्दनः। आदितेयप्रियो दैत्यभीकरश्चेन्दुशेखरः। जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः। पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः। रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः। सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः। भद्रासूर्यसुतानाथो लीलामानुषविग्रहः। सहस्रषोडशशस्त्रीशो भोगमोक्षैकदायकः। वेदान्तवेद्यः संवेद्यो वैद्यब्रह्माण्डनायकः। गोवर्धनधरो नाथः सर्वजीवदयापरः। मूर्तिमान् सर्वभूतात्मा आर्त्राणपरायणः। सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः। षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः। महानुभावः कैवल्यदायको लोकनायकः। आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः। असमानः समस्तात्मा शरणागतवत्सलः। उत्पत्तिस्थितिसंहारकारणं सर्वकारणं। गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः। विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः। सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः। आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः। कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः। भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः। दमघोषसुतद्वेषी बाणबाहुविखण्डनः। भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः। कौन्तेयप्रियबन्धुश्च पार्थ्यस्यन्दनसारथिः। नारसिंहो महावीरः स्तम्भजातो महाबलः। प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः। उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः। गजेन्द्रवरदः स्वामी सर्वदेवनमस्कृतः। शेषपर्यङ्कशयनो वैनतेयरथोजयी। अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः। योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः। योगिहृत्पङ्कजावासो योगमायासमन्वितः। नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः। सुषुम्णामार्गसञ्चारी देहस्यान्तरसंस्थितः। देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः। सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः। तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः। ब्रह्मण्यः सर्वधर्मज्ञः। शान्तो दान्तो गतक्लमः। श्रीनिवास सदानन्दो विश्वमूर्तिर्महाप्रभुः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। समस्तभुवनाधारः समस्तप्राणरक्षकः। समस्तसर्वभावज्ञो गोपिकाप्राणवल्लभः। नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः। व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः। पूर्णानन्दघनीभूतो गोपवेशधरो हरिः। कलापकुसुमश्यामः कोमलः शान्तविग्रहः। गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः। वेणुवादरतः श्रेष्ठो देवानां हितकारकः। बालक्रीडासमासक्तो नवनीतस्य तस्करः। गोपालकामिनीजारश्चोरजारशिखामणिः। परञ्ज्योतिः पराकाशः परावासः परिस्फुटः। अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः। सप्तकोटिमहामन्त्रशेखरो देवशेखरः। विज्ञानज्ञानसन्धानस्तेजोराशिर्जगत्पतिः। भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः। भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः। भक्ताधीनमनाः पूज्यो भक्तलोकशिवङ्करः। भक्ताभीष्टप्रदः सर्वभक्ताघोघनिकृन्तनः। अपारकरुणासिन्धुर्भगवान् भक्ततत्परः। फलश्रुतिः। इति श्रीराधिकानाथसहस्रं नाम कीर्तनं। स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं। वैष्णवानां प्रियकरं महारोगनिवारणं। ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा। परद्रव्यापहरणं परद्वेषसमन्वितं। मानसं वाचिकं कायं यत्पापं पापसम्भवं। सहस्रनाम पठानात् सर्वं नश्यति तत्क्षणात्। महादारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान्। कार्तिक्यां सम्पठेद्रात्रौ शतमष्टोत्तरं क्रमात्। पीताम्बरधरो धीमान् सुगन्धिपुष्पचन्दनैः। पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च। राधाध्याननाङ्कितो धीरो वनमालाविभूषितः। शतमष्टोत्तरं देवी पठेन्नाम सहस्रकं। तुलसीमालया युक्तो वैष्णवो भक्तितत्परः। रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे। ब्राह्मणं पूजयित्वा च भोजित्वा विधानतः। यः पठेद्विष्णवो नित्यं स याति हरिमन्दिरं। कृष्णेनोक्तं राधिकायै मयि प्रोक्तं पुरा शिवे। नारदाय मया प्रोक्तं नारदेन प्रकाशितं। मया त्वयि वरारोहे प्रोक्तमेतत् सुदुर्लभं। गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन। शठाय पापिने चैव लम्पटाय विशेषतः। न दातव्यं न दातव्यं न दातव्यं कदाचन। देयं शिष्याय शान्ताय विष्णुभक्तिरताय च। गोदानब्रह्मयज्ञादेवार्जपेयशतस्य च। अश्वमेधसहस्रस्य फलं पाठे भवेद् ध्रुवम्। एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः। आहारं ब्रह्मणे दत्त्वा दक्षिणां स्वर्णभूषणं। तत् आरम्भकर्तास्मात् सर्वं प्राप्नोति मानवः। शतावृतं सहस्रं च यः पठेद्वैष्णवो जनः। श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात्। यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति। न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित्। सर्पादिभूतयक्षाद्या नश्यन्ति नात्र संशयः। श्रीगोपालो महादेवी। वसेत्तस्य गृहे सदा। गृहे यत्र सहस्रं च नाम्ना तिष्ठति पूजितम्।